शशि पुरंधराभ्यं नमः। ओम मातृ पितृ चरणकमलेभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम इष्टदेवताभ्यो नमः। ओम स्थानदेवताभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। ओम सूर्यादि ग्रहेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यं देवीभ्यो नमः। एतत् প্রধান দেবতা কোটি দিব এই পানি। এতৎ করমং প্রধান দেবতা সাম্ব সদা শিব যোগেশ্বর মহারুদ্রায় নমো নমঃ। লক্ষ্মীপতে যুগং স্মরামি সর্বদা সর্বকার্যেষু নাস্তি शेषं मम मङ्गलं देशं हृदि भगवान् मङ्गलाय तनो हरिः नामूर्ति सञ्जयस्ति संकृतस्ति पराजयः देशामिन्दिवरस्यामु हृदयस्तु जनार्दनन्। नमस्कार परन्तु नमस्ते। गुरु ब्रह्मां गुरु विष्णु गुरुदेवं महेश्वरः गुरु साक्षात् परम ब्रह्मं तस्मै श्री गुरवे नमः। गुरुदेवाय नमो नमः। जगन्नाथादि चतुर्धामूर्तिं समस्त नमस्कार कुरु। नीलाचल निवासाय नित्याय परमात्मने बलभद्रं सुभद्राभ्यां जगन्नाथाय ते नमः। ॐ नमः शिवाय शान्ताय कारणाय हेतवे निवेदयामि जगदानं पार्वती परमेश्वर। ॐ चरणावसति नारदं। भस्मलेपन। हरे देवी।